શ્રી સ્વામિનારાયણો જયતી. શ્રીજી બાપા, સ્વામી બાપા. શિક્ષાપત્રી ધ્યાન શ્લોકાઃ. વિજ્ઞાને વિલયં ગતે પ્રસરતિ ક્ષોણ્યામ તમસ્યાંતરે દિङ्મૂઢેષુ ભવાદ્વગેષુ પરિતઃ પીડૈકશેષે વિધૌ કારુણ્યાદવતીર્ય મુક્તિજનનીં શિક્ષામદાદ્યામિમાં સાક્ષાદક્ષરદેવ્યધામનિલયસ્તામન્વહં ચિંતયે. સંસારકર્દમવિવર્તન પંકિલાનાં નૈર્મલ્યમાકલયિતું રચિતાવતારાં આવિદ્યસંતમસનિર્હરણે સમર્થા માદેશપત્રી ભવતિ મનુચિંતયામિ. કાપ્યંજનશલાકેય મંતસ્તિમિરહારિણી પ્રજ્ઞાદૃષ્ટિ પ્રકાશાય શિક્ષાપત્ર્યુપસેવ્યતામ. નાનાદેશનિવાસી શિષ્યજનતા મુદ્દિશ્ય યાવિષ્કૃતા સાક્ષાદક્ષરવાસિના નૃવપુષા નારાયણેન સ્વયં. સાત્વં સંગ્રથિતાસि પાવનિશતા નંદર્ષિણા ગ્રંથત શિક્ષાપત્રી ભવાપહંત્રી ભવતી મંબાન્વહં ચિંતયે. શતાનંદેન મુનિના મધ્યે સત્સંગી જીવનમ ગ્રથિતાં ભગવત પ્રોક્તાં શિક્ષાપત્રીમહં શ્રયે. સમસ્ત શાસ્ત્ર દુગ્ધાબ્ધિ મધ્યુદ્ધૃતમનુત્તમં શિક્ષાપત્ર્યમૃતં કિંચિદમૃતત્વાય કલ્પતે. શિક્ષાપત્ર્યમૃતં યદેવ સહજા નંદ શરણ્ય સતામ દેવઃ પ્રાશયદાશ્રિતાનિહ મુકુન્દાનંદ મુખ્યાન પુરા. યત્પીત્વા પ્રભવન્તિ સંપદમના યાસેન તામાસુરી મુચ્છેતું તદુપાસ્મહે ભવભય પ્રધ્વંસનૈકૌષધમ. સંસારસાગરગતાન સ્વયમુદ્દિધીર્ષુ શ્રેયસ્તદેકમખિલેષ્વભિકાંક્ષમાણ. આદેશમાલિખિતુમાદૃતપત્રલેખો નારાયણ સ્ફુરતુ મે હૃદિવર્ણિવેશ. વ્યંજયન્નાશ્રિતસ્નેહં મુગ્ધસ્મિતમુખાંબુજ આદેશમાલિખન્નસ્તુ હૃદિ મે ધર્મનંદન. સ્વામિનારાયણસ્યૈતત્ સ્વરૂપમપરં હરે. શિક્ષાપત્ર્યાત્મના ભૂમૌ ચકાસ્ત્યખિલમંગલમ. શિક્ષાપત્રી સમસ્ત શિષ્ય નિવહૈ રભ્યર્થિતેનાદરાત દેવેનાખિલ કારણેન સહજા નંદેન યાવિષ્કૃતા. તામ ત્વાં સર્વફલપ્રદાં ભગવતો દેવસ્ય તસ્યાપરાં મૂર્તિં દેવી વિભાવયન્નનુદિनं
सेवे मुहुः प्रेमत। शिक्षापत्र्यमृतं हिताय जगता मा विष्कृतं यन्मया मद्भक्तैरिदमादरादनुदिनं सेव्यं समस्तैरपि। इत्यादिष्टमनुस्मरन् भगवत प्रेम्णान्वहं य पठेत् शिक्षापत्रमिदं स याति परमं धामाक्षरं शाश्वतम्। श्री शिक्षापत्री। वामे यस्य स्थिता राधा श्रीश्च यस्यास्ति वक्षसि वृन्दावनविहारं तं श्रीकृष्णं हृदि चिन्तये। लिखामि सहजानन्द स्वामी सर्वान्निजाश्रितान् नानादेशस्थितान् शिक्षा पत्रीं वृत्तालयस्थितः। भ्रात्रो रामप्रतापेच्छा रामयोर्धर्मजन्मनो यावयोध्याप्रसादाख्य रघुवीराभिधौ सुतौ मुकुन्दानन्दमुख्याश्च नैष्टिका ब्रह्मचारिणः गृहस्थाश्च मया राम भट्टाद्याये मदाश्रया सधवा विधवा योषा याश्च मच्छिष्यतां गता मुक्तानन्दादयो येषु साधवश्चाखिला अपि स्वधर्मरक्षिका मेतैः सर्वैर्वाच्या सदाशिष श्रीमन्नारायण स्मृत्या सहिता शास्त्रसम्मता एकाग्रेणैव मनसा पत्रीलेख सहेतुक अवधार्योऽयमखिलैः सर्वजीवहितावह ये पालयन्ते मनुजा सच्छास्त्रप्रतिपादितान् सदाचारान् सदा तेऽत्र परत्र च महासुखा तानुलङ्घ्यात्र वर्तन्ते ये तु स्वैरं कुबुद्धयः त इहामुत्र च महल् लभन्ते कष्टमेव हि अतो भवद्भिर्मच्छिष्यै सावधानतयाखिलैः प्रीत्यैतामनुसृत्यैव वर्तितव्यं निरन्तरं कस्यापि प्राणिनो हिंसा नैव कार्यात्र मामकैः सूक्ष्मयोकामत्गुणादेरपि बुद्ध्या कदाचन देवता पितृयागार्थमप्यजादेश्च हिंसनं न कर्तव्यमहिंसैव धर्मः प्रोक्तोऽस्ति यन्महान् स्त्रिया धनस्य वा प्राप्तै साम्राज्यस्यापि वा क्वचित् मनुष्यस्य तु कस्यापि हिंसा कार्या न सर्वथा आत्मघातस्तु तीर्थेऽपि न कर्तव्यश्च न क्रुधा अयोग्याचरणात् क्वापि न विषोद्बन्धनादिना न भक्ष्यं सर्वथा मांसं यज्ञशिष्टमपि क्वचित् न पेयं च सुरामद्यमपि देवनिवेदितम् अकार्याचरणे क्वापि जाते स्वस्य परस्य वा अङ्गच्छेदो न कर्तव्यः शस्त्राद्यैश्च क्रुधापि वा स्तेन कर्म न कर्तव्यं धर्मार्थमपि केनचित् सस्वामि काष्ठपुष्पादि न ग्राह्यं तदनाज्ञया व्यभिचारो न कर्तव्यः पुंभिः स्त्रीभिश्च मां श्रितैः द्यूतादिव्यसनं त्याज्यं नाद्यं भङ्गादिमादकम् अग्राह्यान्नेन पक्वं यत् अन्नं तदुदकं च न जगन्नाथपुरं हित्वा ग्राह्यं कृष्णप्रसाद्यपि मिथ्यापवादकस्मिंश्चित् अपि स्वार्थस्य सिद्धये नारोप्यो नापशब्दाश्च भाषणीयः कदाचन देवतातीर्थविप्राणां साध्वीनां च सतामपि वेदानां न च कर्तव्या
निन्दाश्रव्या न च क्वचित् देवतायै भवेद्यस्यै सुरामांसनिवेदनं यत्पुरोजादिहिंसा च न भक्ष्यं तन्निवेदितं दृष्ट्वा शिवालयादीनि देवागाराणि वर्त्मनि प्रणम्य तानि तद्देव दर्शनं कार्यमादरात् स्ववर्णाश्रमधर्मो यः सहातव्यो न केनचित् परधर्मो न चाचर्यो न च पाखण्डकल्पितः कृष्णभक्ते स्वधर्माद्वा पतनं यस्य वाक्यतः स्यात्तन्मुखान्न वैश्रव्या कथावार्ताश्च वा प्रभो स्वपरद्रोहजननं सत्यं भाष्यं न कर्हिचित् कृतघ्नसङ्गस्त्यक्तव्यो लुञ्चाग्राह्या न कस्यचित् चोरपापी व्यसनीनां सङ्गः पाखण्डिनां तथा कामीनां च न कर्तव्यो जनवञ्चनकर्मणां भक्तिं वा ज्ञानमालम्ब्य स्त्रीद्रव्यरसलोलुभा पापे प्रवर्तमानाशु कार्यस्तेषां न सङ्गमः कृष्णावताराणां खण्डनं यत्र युक्तिभिः कृतं स्यात्तानि शास्त्राणि न मान्यानि कदाचन अगालितं न पातव्यं पानीयं च पयस्तथा स्नानादिनैव कर्तव्यं सूक्ष्मजन्तुमयाम्भसा यदौषधं च सूरया सम्पृक्तं पललेन वा अज्ञातवृत्तवैद्येन दत्तं चाद्यं न तत्क्वचित् स्थानेषु लोकशास्त्राभ्यां निषिद्धेषु कदाचन मलमूत्रोत्सर्जनं च न कार्यं स्थीवनं तथा अद्वारेण न निर्गम्यं प्रवेष्टव्यं न तेन च स्थाने सस्वामिके वास कार्यो पृष्ट्वा न तत्पतिं ज्ञानवार्ताश्रुतिर्नार्या मुखात् कार्या न पुरुषै न विवादः स्त्रिया कार्यो न राज्ञा न च तज्जनैः अपमानो न कर्तव्यो गुरूणां च वरीयसां लोके प्रतिष्ठितानां च विदुषां शस्त्रधारिणां कार्यं न सहसा किञ्चित् कार्यो धर्मस्तु सत्वरं पाठनीयाधितविद्या कार्यः सङ्गोन्वहं सतां गुरुदेवनृपेक्षार्थं न गम्यं रिक्तपाणिभिः विश्वासघातो नो कार्य स्वश्लाघा स्वमुखेन च यस्मिन् परिहितेऽपीषुर्दृश्यान्यङ्गानि चात्मनः तद्दुष्यं वसनं नैव परिधार्यं मदाश्रितैः धर्मेण रहिता कृष्ण भक्तिः कार्या न सर्वथा अग्ननिन्दाभयान्नैव त्याज्यं श्रीकृष्णसेवनम् उत्सवाहेषु नित्यं च कृष्णमन्दिरमागतैः पुंभि स्पृश्या न वनितास्तत्र ताभिश्च पुरुषा कृष्णदीक्षां गुरोः प्राप्तैः स्थूलसीमालिके गले धार्ये नित्यं चोर्ध्वपुण्ड्रं ललाटादौ द्विजातिभिः तत्तु गोपीचन्दनेन चन्दनेनाथवा हरेः कार्यं पूजावशिष्टेन केसरादियुतेन च तन्मध्ये एव कर्तव्य पुण्ड्रद्रव्येण चन्द्रक कुङ्कुमेनाथवा वृत्तो राधालक्ष्मीप्रसादिना सच्छुद्रा कृष्णभक्ताये तैस्तु मालोर्ध्वपुण्ड्रके द्विजातिवद्धारण्ये निजधर्मेषु संस्थितैः भक्तैस्तदितरैर्माले चन्दनादिन्धनोद्भवे धार्ये कण्ठे ललाटेऽथ कार्यः केवलचन्द्रक त्रिपुण्ड्ररुद्राक्षधृतिर्येषां स्यात् स्वकुलागता तैस्तु विप्रादिभिः क्वापि
न त्याज्या सा मदाश्रितैः एकात्म्यमेव विज्ञेयं नारायणमहेशयोः उभयोर्ब्रह्मरूपेण वेदेषु प्रतिपादनात् शास्त्रोक्त आपधर्मो यः स त्वल्पापदिकर्हिचित् मदाश्रितैर्मुख्यतया ग्रहीतव्यो न मानवैः प्रत्यहं तु प्रबोद्धव्यं पूर्वमेवोदयाद्रवे विधाय कृष्णस्मरणं कार्यशौचविधिस्ततः उपविश्यैव चैकत्र कर्तव्यं दन्तधावनं स्नात्वा शुच्यम्बुना धौते परिधार्ये च वाससि उपविश्य ततः शुद्ध आसने शुचिभूतले असंकीर्ण उपस्पृश्यं प्राङ्मुखं वोत्तरामुखं कर्तव्यमूर्ध्वपुण्ड्रं च कुम्भीरेव सचन्द्रकं कार्यसधवनारेभिर्भाले कुम्कुमचन्द्रक पुण्ड्रं वा चन्द्रको भाले न कार्यो मृतनाथया मनसा पूजनं कार्यं ततः कृष्णस्य चाखिलैः प्रणम्य राधाकृष्णस्य लेख्यार्चां तत् आदरात् शक्त्या झपित्वा तन्मन्त्रं कर्तव्यं व्यावहारिकं ये त्वम्बरीशवद्भक्ता स्युरिहात्मनिवेदिनः तैश्च मानसपूजान्तं कार्यमुक्तक्रमेण वै शैले वा धातुजामूर्ति शालग्रामोर्च एव तैः द्रव्यैर्यथाप्ते कृष्णस्य जप्योथाष्टाक्षरो मनु स्तोत्रादेरथ कृष्णस्य पाठः कार्यः स्वशक्तितः तथानधेत गिर्वाणैः कार्यं तन्नाम कीर्तनं हरेर्विधाय नैवेद्यं भोज्यं प्रासादिकं ततः कृष्णसेवापरैः प्रीत्या भवितव्यं च तैः सदा प्रोक्तास्ते निर्गुणा भक्ता निर्गुणस्य हरिर्यतः सम्बन्धात् तत्क्रियाः सर्वा भवन्त्येव हि निर्गुणा भक्तैरेतैस्तु कृष्णाय नर्पितं वार्यपि क्वचित् न पेयं नैव भक्ष्यं च पत्रकन्दफलाद्यपि सर्वैरशक्तो वार्धक्यात् गरीयस्यापदाथवा भक्ताय कृष्णमन्यस्मै दत्त्वा वृत्यं यथा बलम् आचार्येणैव दत्तं यच्च तेन प्रतिष्ठितं कृष्णस्वरूपं तत्सेव्यं वन्द्यमेवेतरत्तु यत् भगवन् मन्दिरं सर्वैः सायं गन्तव्यमन्वहं नाम संकीर्तनं कार्यं तत्रुच्चैराधिकापते कार्यास्तस्य कथावार्ता श्रव्याश्च परमादरात् वादित्रसहितं कार्यं कृष्णकीर्तनमुत्सवे प्रत्यहं कार्यमित्थं हि सर्वैरपि मदाश्रितैः संस्कृतप्राकृतग्रन्था व्यासश्चापि यथामति यादृशैर्यौगुणैर्युक्तस्तादृशे स तु कर्मणि योजनीयो विचार्यैव नान्यथा तु कदाचन अन्नवस्त्रादिभिः सर्वे स्वकीयाः परिचारकाः सम्भावनीयाः सततं यथा योग्यं यथा धनं यादृग्गुणो यः पुरुषस्तादृशा वचनेन सह देशकालानुसारेण भाषणीयो न चान्यथा गुरुभूपालवरसिष्ठ त्यागी विद्वत्तपस्विनाम् अभ्युत्थानादिना कार्य सन्मानो विनयान्वितैः नोरौ कृत्वा पादमेकं गुरुदेव नृपान्तिके उपवेश्यं सभायां च जानुबद्ध्वा न वाससा विवादो नैव कर्तव्य स्वाचार्येण सह क्वचित् पूज्योन्न धनवस्त्राद्यैर्
यथाशक्ति स चाखिलै तमायान्तं निशम्याशु प्रत्युद्गन्तव्यमादरात् तस्मिन् यात्यनुगम्यं च ग्रामान्तावधिमच्छ्रितैः अपि भूरि फलं कर्म धर्मापेतं भवेद्यदि आचर्यं तर्हि तन्नैव धर्मः सर्वार्थदोस्तिः पूर्वैर्महद्भिरपि यद् अधर्माचरणं क्वचित् कृतं स्यात् तत्तु न ग्राह्यं ग्राह्यो धर्मस्तु तत्कृतः गुह्यवार्ता तु कस्यापि प्रकाश्या नैव कुत्रचित् समदृष्ट्या न कार्यश्च यथार्हार्चा व्यतिक्रमः विशेषनियमो धार्यश्चातुर्मास्येऽखिलैरपि एकस्मिन् श्रावणे मासे सत्त्वशक्तैस्तु मानवैः विष्णोः कथायाः श्रवणं वाचनं गुणकीर्तनं महापूजा मन्त्रजपः स्तोत्रपाठप्रदक्षिणा साष्टाङ्गप्रणतिश्चेति नियमा उत्तमा मता एतेष्वेकतमो भक्त्या धारणीयो विशेषतः एकादशीनां सर्वासां कर्तव्यं व्रतमादरात् कृष्णजन्मदिनानां च शिवरात्रेश्च सोत्सवम् उपवासदिने त्याज्या दिवानिद्रा प्रयत्नतः उपवासस्तया नश्येन् मैथुनेनैव यन्नृणां सर्ववैष्णवराजश्री वल्लभाचार्यनन्दन श्रीविठ्ठलेशः कृतवान् यं व्रतोत्सवनिर्णयं कार्यास्तमनुसृत्यैव सर्व एव व्रतोत्सवा सेवारीतिश्च कृष्णस्य ग्राह्या तदुदितैव हि कर्तव्या द्वारिका मुख्य तीर्थयात्रा यथाविधि सर्वैरपि यथाशक्ति भाव्यं दीनेषु वत्सलैः विष्णु शिवो गणपतिः पार्वती च दिवाकरः एताः पूज्यतया मान्या देवताः पञ्चमामकैः भूताद्युपद्रवे क्वापि वर्म नारायणात्मकं जप्यं च हनुमन्मन्त्रो जप्यो न क्षुद्रदैवतः रवेरिन्दोश्चोपरागे जायमाने पराक्रिया हित्वा शुचिभिः सर्वैः कार्यः कृष्णमनोर्जप जातायामथ तन्मुक्तौ कृत्वा स्नानं सचेलकं देयं दानं गृही जनैः शक्त्यान्यैस्त्वर्च्य ईश्वर जन्मा शौचमृता शौचं स्वसबन्धानुसारतः पालनीयं यथा शास्त्रं चातुर्वर्ण्यजनैर्मम भाव्यं शमदमक्षान्ति सन्तोषादिगुणान्वितैः ब्राह्मणैः शौर्यधैर्यादि गुणोपेतैश्च बाहुजैः वैश्यैश्च कृषिवाणिज्य कुसीदमुखवृत्तिभिः भवितव्यं तथा शूद्रैर्द्विजसेवादिवृत्तिभिः संस्काराश्चान्निकं श्राद्धं यथा कालं यथा धनं स्वस्वगृह्यानुसारेण कर्तव्यं च द्विजन्मभिः अज्ञानाज्ञानतो वापि गुरु वा लघुपातकं क्वापि स्यात् तर्हि तत्प्रायश्चित्तं कार्यं स्वशक्तितः वेदाश्च व्याससूत्राणि श्रीमद्भागवताभिधं पुराणं भारते तु श्रीविष्णो नाम सहस्रकं तथा श्रीभगवद्गीता नीतिश्च विदुरोदिता श्रीवासुदेवमाहात्म्यं स्कान्दवैष्णवखण्डकं धर्मशास्त्रान्तर्गता च याज्ञवल्क्य ऋषे स्मृति एतान्यष्टममेष्टानि सच्छास्त्राणि भवन्ति हि स्वहितेच्छुभिरेतानि मच्छिष्यै सकलैरपि श्रोतव्यान्यथ पाठ्यानि
कथनेयानि च द्विजै तत्राचारव्यवहृते निष्कृतानां च निर्णये ग्राह्यामिताक्षरोपेता याज्ञवल्क्यस्य तु स्मृति श्रीमद्भागवतस्यैषु स्कन्धौ दशमपञ्चमौ सर्वाधिकतया ज्ञेयौ कृष्णमाहात्म्यबुद्धये दशमः पञ्चमः स्कन्धो याज्ञवल्क्यस्य च स्मृति भक्तिशास्त्रं योगशास्त्रं धर्मशास्त्रं क्रमेण मे शारीरकाणां भगवद्गीतायाश्चावगम्यताम् रामानुजाचार्यकृतं भाष्यमाध्यात्मिकं मम एतेषु यानि वाक्यानि श्रीकृष्णस्य वृषस्य च अत्युत्कर्षपराणि स्युस्तथा भक्तिविरागयो मन्तव्यानि प्रमाणानि तान्येवेतर्वाक्यतः धर्मेण सहिता कृष्ण भक्तिः कार्येति तद्रः धर्मो ज्ञेयः सदाचार श्रुतिस्मृत्युपपादित माहात्म्यज्ञानयुगभूरि स्नेहो भक्तिश्च माधवे वैराग्यं ज्ञेयमप्रीतिः श्रीकृष्णेतरवस्तुषु ज्ञानं च जीवमायेश रूपाणां सुष्ठु वेदनं हृत्स्थोणुसूक्ष्मचिद्रूपो ज्ञाता व्याप्याखिलां तनुं ज्ञानशक्त्या स्थितो जीवो ज्ञेयो छेद्यादिलक्षण त्रिगुणात्मा तमः कृष्ण शक्तिर्देहस्तदीययो जीवस्य चाहं ममता हेतुर्मायावगम्यतां हृदये जीववज्जीवे योऽन्तर्यामी तया स्थितः ज्ञेयः स्वतन्त्र ईशोऽसौ सर्वकर्मफलप्रद स श्रीकृष्णः परं ब्रह्म भगवान् पुरुषोत्तमः उपास्य इष्टदेवो न सर्वाविर्भावकारणं स राधयायुतो ज्ञेयो राधाकृष्ण इति प्रभु रुक्मिण्या रमयोपेतो लक्ष्मीनारायणः सहि ज्ञेयोऽर्जुनेन युक्तोऽसौ नरनारायणाभिधः बलभद्रादियोगेन तत्तन्नामोच्यते स च एते राधादयो भक्तास्तस्य शुपार्श्वतः क्वचित् तदङ्गेति स्नेहात् स तु ज्ञेयस्तदैकल अतश्चास्य स्वरूपेषु भेदो ज्ञेयो न सर्वथा चतुरादिभुजत्वं तु द्विबाहोस्तस्य चैच्छिकं तस्यैव सर्वथा भक्तिः कर्तव्या मनुजैर्भुवि निःश्रेयसकरं किञ्चित् तत्तोऽन्यन्नेति दृश्यतां गुणिनां गुणवत्ताया ज्ञेयं ह्येतत्परं फलं कृष्णे भक्तिश्च सत्सङ्गो न्यथा यान्ति विदोप्यद कृष्णस्तदवताराश्च ध्येयास्तत्प्रतिमापि च न तु जीवानृदेवाद्या भक्ता ब्रह्मविदोऽपि च निजात्मानं ब्रह्मरूपं देहत्रयविलक्षणं विभाव्यतेन कर्तव्या भक्तिः कृष्णस्य सर्वदा श्रव्य श्रीमद्भागवत दशमस्कन्ध आदरात् प्रत्यहं वा सकृद्वर्षे वर्षे वाच्योऽथ पण्डितैः कारणीया पुरश्चर्या पुण्यस्थानेश शक्तितः विष्णुनाम सहस्रादे चापि कार्येप्सितप्रदा दैव्यामापदि कष्टायां मानुष्यां वाग्दादिषु यथा स्वपररक्षा स्यात् तथा वृत्त्यं न चान्यथा देशकालवयोवित्त जातिशक्त्यनुसारतः आचारो व्यवहारश्च निष्कृतं चावधार्यतां मतं विशिष्टाद्वैतं मे गोलोको धाम चेप्सितं तत्र ब्रह्मात्मना कृष्ण
सेवा मुक्तिश्च गम्यताम्। एते साधारणा धर्मा स्त्रीणां पुंसां च सर्वतः मदाश्रितानां कथिता विशेषानथ कीर्तये। मज्येष्ठावर्ज भ्रातृ सुताभ्यां तु कदाचन स्वासन्न सम्बन्धहीना नोपदेश्या हि योषित। न स्पृष्टव्याश्च ताः क्वापि भाषणीयाश्च तानहि। क्रौर्यं कार्यं न कस्मिंश्चिन् न्यासो रक्ष्यो न कस्यचित्। प्रतिभूत्वं न कस्यापि कार्यं च व्यावहारिके। भिक्षया पदते क्रम्या न तु कार्यमृणं क्वचित्। स्वशिष्यार्पितधान्यस्य कर्तव्यो विक्रयो न च। जीर्णं दत्त्वा नवीनं तु ग्राह्यं तन्नैव विक्रय। भाद्रशुक्लचतुर्थ्यां च कार्यं विघ्नेशपूजनम्। ईशकृष्णचतुर्दश्यां कार्यार्चा च हनुमत। मदाश्रितानां सर्वेषां धर्मरक्षणहेतवे। गुरुत्वे स्थापिताभ्यां च ताभ्यां दीक्ष्या मुमुक्षव। यथाधिकारं संस्थाप्य स्वे स्वे धर्मे निजाश्रिता। मान्याः सन्तश्च कर्तव्य सच्छास्त्राभ्यास आदरात्। मया प्रतिष्ठापितानां मन्दिरेषु महत्सु च लक्ष्मीनारायणादीनां सेवा कार्या यथाविधि। भगवन् मन्दिरं प्राप्तो योऽन्नार्थी कोऽपि मानव आदरात् स तु सम्भाव्यो दानेनान्नस्य शक्तितः। संस्थाप्य विप्रं विद्वांसं पाठशालां विधाप्य च प्रवर्तनीया सद्विद्या भुवि यत् सुकृतं महत्। अथैतयोस्तु भार्याभ्यामाज्ञया पत्युरात्मनः। कृष्णमन्त्रोपदेशश्च कर्तव्यः स्त्रीभ्य एव हि। स्वासन्नसम्बन्धहीना नरास्ताभ्यां तु कर्हिचित्। न स्पृष्टव्या न भाष्याश्च तेभ्यो दर्श्यं मुखं न च। गृहाख्याश्रमिणो येषु पुरुषा मदुपाश्रिता। स्वासन्नसम्बन्धहीना न स्पृश्या विधवाश्च तैः। मात्रा स्वस्रा दुहित्रा वा विजने तु वयस्थया। अनापदीन तैस्तेयं कार्यं दानं न योषित। प्रसंगो व्यवहारेण यस्याः केनापि भूपते। भवेत् तस्याः स्त्रियाः कार्य प्रसंगो नैव सर्वथा। अन्नाद्यै शक्तितोऽभ्यर्चो ह्यति स्थिस्तैर्गृहागतः। दैवं पित्रं यथाशक्ति कर्तव्यं च यथोचितं। यावज्जीवं च शुश्रूषा कार्या मातुः पितुर्गुरो। रोगार्तस्य मनुष्यस्य यथाशक्ति च मामकै। यथाशक्त्युद्यमः कार्यो निजवर्णाश्रमोचितः। मुष्कछेदो न कर्तव्यो वृषस्य कृषिवृत्तिभिः। यथाशक्ति यथा कालं संग्रहोन्न धनस्य तैः। यावद्व्ययं च कर्तव्य पशुमद्भिस्तृणस्य च। गवादीनां पशूनां च तृणतोयादिभिर्यदि सम्भावनं भवेत् स्वेन रक्ष्यास्ते तर्हि नान्यथा। ससाक्ष मन्त्रालेखं पुत्रमित्रादिनापि च। भुवित्तदानादानाभ्यां व्यवहार्यं न कर्हिचित्। कार्ये वैवाहिके स्वस्या न्यस्य वार्प्य धनस्य तु। भाषाबन्धो न कर्तव्य ससाक्ष्यं लेखमन्तरा। आयद्रव्यानुसारेण व्ययः कार्यो हि सर्वदा। अन्यथा तु महद्दुःखं भवेदित्यवधार्यताम्। द्रव्यस्यायो भवेद्यावान् व्ययो वा व्यावहारिके। तौ संस्मृत्य स्वयं लेख्यौ
स्वक्षरैः प्रतिवासरम् निजवृत्त्युद्यम प्राप्त धनधान्यादितश्च तैः अर्प्योदशांश कृष्णाय विंशोषस्त्वेह दुर्बलै एकादशी मुखानां च व्रतानां निजशक्तितः उद्यापनं यथाशास्त्रं कर्तव्यं चिन्तितार्थदं कर्तव्यं कारणीयं वा श्रावणे मासि सर्वथा बिल्वपत्रादिभिः प्रीत्या श्रीमहादेवपूजनं स्वाचार्यान्नऋणं ग्राह्यं श्रीकृष्णस्य च मन्दिरात् ताभ्यां स्वव्यवहारार्थं पात्रभूषां सुखादि च श्रीकृष्णगुरुसाधूनां दर्शनार्थं गतौ पथि तत्स्थानेषु च न ग्राह्यं परान्नं निजपुण्यहृत् प्रतिज्ञातं धनं देयं यत् स्यात् तत्कर्मकारिणे न गोप्यमृणशुद्ध्यादि व्यवहार्यं न दुर्जनैः दुष्कालस्य रिपूणां वा नृपस्योपद्रवेण वा लज्जाधनप्राणनाश प्राप्तः स्याद्यत्र सर्वथा मूलदेशोऽपि सश्वेषां सद्य एव विचक्षणैः त्याज्यो मदाश्रितैस्तेयं गत्वा देशान्तरं सुखम् आढ्यैस्तु गृहीभिः कार्या अहिंसा वैष्णवामखा तीर्थेषु पर्वषु तथा भोज्या विप्राश्च साधव महोत्सवा भगवतः कर्तव्या मन्दिरेषु तैः देयानि पात्रविप्रेभ्यो दानानि विविधानि च मदाश्रितैर्नृपैर्धर्म शास्त्रमाश्रित्य चाखिला प्रजा स्वपुत्रवत् पाल्या धर्म स्थाप्यो धरातले राज्यांगोपाय षड्वर्गा ज्ञेयास्तीर्थानि चाञ्जसा व्यवहारविदः सभ्या दण्ड्या दण्ड्याश्च लक्षणैः सभर्तुकाभिर्नारीभिः सेव्य स्वपतिरीशवत् अन्धो रोगी दरिद्रो वा षण्ढो वाच्यं न दुर्वच रूपयौवनयुक्तस्य गुणिनोऽन्यनरस्य तु प्रसङ्गो नैव कर्तव्यस्ताभिः साहजिकोऽपि च नरीक्षणाभ्युरुकुचा नुत्तरीया च नो भवेत् साध्वी स्त्री न च भण्डेक्षा न निर्लज्जादिसङ्गिनी भूषासदं सुखधृतिः परगेहोपवेशनं त्याज्यं हास्यादि च स्त्रीभिः पत्यौ देशान्तरं गते विधवाभिस्तु योषाभिः सेव्यः पतिधिया हरि आज्ञायां पितृपुत्रादिर्वृत्यं स्वातन्त्र्यतो न तु स्वासन्नसम्बन्धहीना नरा स्पृश्या न कर्हिचित् तरुणैस्तैश्च तारुणे भाष्यं नावश्यकं विना स्तनन्धयस्य नुः स्पर्शे न दोषोऽस्ति पशोरिव आवश्यके च वृद्धस्य स्पर्शे तेन च भाषणे विद्यानासन्दसम्बन्धात् ताभिः पाठ्या न कापि नु व्रतोपवासैः कर्तव्यो मुहुर्देहदमस्तथा धनं च धर्मकार्येऽपि स्वनिर्वाहोपयोगि यत् देयं ताभिर्न तत्क्वापि देयं चेदधिकं तदा कार्यश्च सकृदाहारस्ताभिः स्वापस्तु भूतले मैथुनाशक्तयोर्वीक्षा क्वापि कार्या न देहिनो वेषो न धार्यस्ताभिश्च सुवासिन्या स्त्रियास्तथा न्यासिन्या वितरागाया विकृतश्च न कर्हिचित् संगो न गर्भपातिन्या स्पर्श कार्यश्च योषित शृङ्गारवार्ता न नृणां कार्याश्रव्या न वै क्वचित् निजसम्बन्धिभिरपि तारुण्ये तरुणैर्नरैः साकं रहसि न स्थेयं
ताभिरापदमन्तरा न होलाखेलनं कार्यं न भूषादेश्च धारणं न धातुसूत्रयुक्सूक्ष्म वस्त्रादेरपि कर्हिचित् सधवा विधवाभेश्च न स्नातव्यं निरम्बरं स्वरजोदर्शनं स्त्रीभिर्गोपनीयं न सर्वथा मनुष्यं चांसुकादीनि नारी क्वापि रजस्वला दिनत्रयं स्पृशेन्नैव स्नात्वा तुर्येऽग्निस्ता स्पृशेत् नैष्ठिकव्रतवन्तो ये वर्णिनो मदुपाश्रया तैः स्पृश्या न स्त्रियो भाष्या न वीक्ष्याश्च ता धिया तासां वार्ता न कर्तव्या न श्रव्याश्च कदाचन तत्पादचारस्थानेषु न च स्नानादिकाः क्रिया देवता प्रतिमां हित्वा लेख्या काष्ठादिजापि वा न योषित प्रतिमा स्पृश्या न वीक्षा बुद्धिपूर्वकं न स्त्री प्रतिकृतिः कार्या न स्पृश्यं योषितों सुखं न वीक्षं मैथुन परं प्राणिमात्रं च तैर्धिया न स्पृश्यो नेक्षणीयश्च नारीवेषधरः पुमान् न कार्यं स्त्रीसमुद्दिश्य भगवद्गुणकीर्तनं ब्रह्मचर्यव्रतत्याग परं वाक्यं गुरोरपि तैर्न मान्यं सदा स्थेयं धीरैस्तुष्टैर्मानिभिः स्वाति नैकट्यमायान्ति प्रसभं वनिता तु या निवारणीया सा भास्य तिरस्कृत्यापि वादृतं प्राणापद्युपपन्नायां स्त्रीणां स्वेषां च वा क्वचित् तदा स्पृष्ट्वापि तद्रक्षा कार्या सम्भास्यताश्च वा तैलाभ्यङ्गो न कर्तव्यो न धार्यं चायुधं तथा वेषो न विकृतो धार्यो जेतव्या रसना च तैः परिवेषणकर्ती स्याद्यत्र स्त्रीविप्रवेश्मनि न गम्यं तत्र भिक्षार्थं गन्तव्यमितरत्र तु अभ्यासो वेदशास्त्राणां कार्यश्च गुरुसेवनं वर्ज्य स्त्रीणामिव स्त्रैण पुंसां सङ्गश्च तैः सदा चर्मवारी न वैपेयं जात्या विप्रेण केनचित् पलाण्डुलशुनाद्यं च तेन भक्ष्यं न सर्वथा स्नानं सन्ध्यां च गायत्री जपं श्रीविष्णुपूजनम् अकृत्वा वैश्वदेवं च कर्तव्यं नैव भोजनं साधवो येथ तैः सर्वैर्नैष्ठिकः ब्रह्मचारिवत् स्त्रीस्त्रैणसङ्गादिवर्ज्यं जेतव्याश्चान्तरारय सर्वेन्द्रियाणि जेयानि रसना तु विशेषतः न द्रव्यसङ्ग्रहकार्य कारणीयो न केनचित् न्यासो रक्षो न कस्यापि धैर्यं त्याज्यं न कर्हिचित् न प्रवेशयितव्या च स्वावासे स्त्री कदाचन न च सङ्घं विना रात्रौ चलितव्यमनापदि एकाकिभिर्न गन्तव्यं तथा क्वापि विना पदम् अनर्घ्यं चित्रितं वास कुसुम्भाद्यैश्च रञ्जितं न धार्यं च महावस्त्रं प्राप्तमन्येच्छयापि तत् भिक्षां सभां विना नैव गन्तव्यं गृहिणो गृहं व्यर्थकालो न नेतव्यो भक्तिं भगवतो विना पुमानेव भवेद्यत्र पक्वान्न परिवेषणः ईक्षणादि भवेन्नैव यत्र स्त्रीणां च सर्वथा तत्र गृहे गृहे भोक्तुं गन्तव्यं साधुभिर्मम अन्यथा मान्नमर्थित्वा पाकः कार्यः स्वयं च तैः आर्षभो भरतः पूर्वं जड विप्रो यथा भुवि अवर्ततात्र परम
हंसैर्वृत्यं तथैव तै वर्णिभिः साधुभिश्चेतैर्वर्जनीयं प्रयत्नत ताम्बूलस्याहि फेनस्य तमालादेश्च भक्षणं संस्कारेषु न भोक्तव्यं गर्भाधानमुखेषु तै प्रेतश्राद्धेषु सर्वेषु श्राद्धे च द्वादशाहिके दीवा स्वापो न कर्तव्यो रोगाद्यापदमन्तरा ग्राम्यवार्ता न कार्या च न श्रव्या बुद्धिपूर्वकं स्वप्यं न तैश्च खट्वायां विना रोगादिमापदं निश्छद्मवर्तितव्यं च साधूनामग्रतः सदा गालिदानं ताडनं च कृतं कुमतिभिर्जनैः क्षन्तव्यमेव सर्वेषां चिन्तनीयं हितं च तैः दूतकर्म न कर्तव्यं पैशूनं चारकर्म च देहे हन्ता च ममता न कार्या स्वजनादिषु इति संक्षेपतो धर्मा सर्वेषां लिखिता मया साम्प्रदायिकग्रन्थेभ्यो ज्ञेय येषां तु विस्तर सच्छास्त्राणां समुद्धृत्य सर्वेषां सारमात्मना पत्रेयं लिखिता नृणामभीष्टफलदायिनी इमामेव ततो नित्यमनुसृत्य ममाश्रितै यतात्मभिर्वर्तितव्यं न तु स्वैरं कदाचन वर्तिष्यन्ते य इत्थं हि पुरुषायोषितस्तथा ते धर्मादिचतुर्वर्ग सिद्धिं प्राप्स्यन्ति निश्चितं नेत्थं य आचरिष्यन्ति ते त्वस्मत्सम्प्रदायतः बहिर्भूता इति ज्ञेयं स्त्रीपुंसैः साम्प्रदायिकैः शिक्षापत्र्यः प्रतिदिनं पाठोष्यामदुपाश्रितैः कर्तव्यो नक्षरज्ञैस्तु श्रवणं कार्यमादरात् वक्त्रभावे तु पूजैव कार्यास्या प्रतिवासरं मद्रूपमिति मद्वाणी मान्येयं परमादरात् युक्ताय सम्पदा दैव्या दातव्येयं तु पत्रिका आसुर्या सम्पदाढ्याय पुंसे देया न कर्हिचित् विक्रमार्कशकस्याब्दे नेत्राष्टवसु भूमिते वसन्ताद्य दिने शिक्षा पत्रेयं लिखिता शुभा निजाश्रितानां सकलार्तिहन्ता सधर्मभक्तेरवनं विधाता दाता सुखानां मनसेप्सितानां तनोतु कृष्णोऽखिलमङ्गलं नः। इति श्री सहजानंद स्वामी लिखिता शिक्षापत्री समाप्ता।